सर्वेभ्यः सुप्रभातम्। मम नाम अक्षरा। अहं द्वितीयकक्षे पठामि। बेङ्गळूरुनगरे वसामि। अहं द्विश्लोकावर्गस्य विद्यार्थिनी अस्मि। अस्माकं गुरुः श्रीमती सविता जोशी। शारदा भुजङ्गप्रियादर्शकम्। शुभस्कोजकुम्भां सुधापूर्णकुम्भां प्रसादावलम्बां प्रपुण्यावलम्बां सदा सेन्दुबिम्बां सदा नोष्टबिम्बां भजे शारदाम्बां मजस्रं मदम्बां कटाक्षे दयाद्रे करे ज्ञानमुद्रां कलाभिर्विनिद्रां कलापै सुभद्रां पुरस्त्रीं विनिद्रां पुरस्तुङ्गभद्रां भजे शारदाम्बां मजस्रं मदम्बां ललामां कपालां लसत्कानलोलां स्वभक्ते कपालां यशश्रीकपोलां करे त्वक्षमालां कनकपद्मलोलां भजे शारदाम्बां मजस्रं मदम्बां सुसीमन्तवेणीं दृशानिर्जितैर्नीं प्रवत्कीरवाणीं नमद्वज्रपाणीं सुधामन्तरास्यां मुदा चिन्त्यवेणीं भजे शारदाम्बां मजस्रं मदम्बां शान्तां सुदेहां जगन्ते कचान्दां प्रसत्सल्लताङ्गीं अनन्तामचिन्त्यां स्वरेतापसैसर्गपूर्वस्थितान्तां भजे शारदाम्बां मजस्रं मदम्बां तुरङ्गे तुरङ्गे मृगेन्द्रे खगेन्द्रे वराळे महेवे महोक्षे विरूढा महत्यां नमम्यां सदा सामरूपां भजे शारदाम्बां मजस्रं मदम्बां ज्वलत्कान्तिवल्लीं जगन्मोहनाङ्गीं भजे मानसाम्भोजशुभ्रान्तभृङ्गीं निजस्तोत्रसङ्गीतभृत्यप्रभाङ्गीं भजे शारदाम्बां मजस्रं मदम्बां भवाम्भोजनेत्राजसम्पूज्यमानां रसन्मन्दहासप्रभावप्रचिह्नां चलच्चलचलाचारुताटङ्ककर्णां भजे शारदाम्बां मजस्रं मदम्बां भजे शारदाम्बां मजस्रं मदम्बां श्री शारदा भुजङ्गप्रियादर्शकं सम्पूर्णम्। धन्यवादाः।